हरि ओम नमो नमः। श्री सरस्वत्यै नमः। अस्माभिः एतावता ह्रस्व दीर्घ प्लुत संज्ञा अवगता। ततः अनन्तरम् अनुनासिकः इत्युक्ते किं तत् कृत्वा एकं सूत्रं दृष्टं। मुखनासिका वचनोनुनासिकः इति तत् सूत्रम् अनुनासिकसंज्ञां विदधाति। अतः ह्रस्वसंज्ञा दीर्घसंज्ञा प्लुतसंज्ञा अवगता। तत् अनन्तरम् उदात्तः कः, अनुदात्तः कः, अनुनासिकः समाहारः कः अथवा स्वरितः कः, तथा अनुनासिक इत्युक्ते किम् इति सर्वं दृष्ट्वा अधुना सवर्णसंज्ञाविधायकम् एकं सूत्रम् अग्रे आगच्छति। सवर्णसंज्ञाविधायकं सूत्रम् अधुना पश्यामः। शेर् करोमि। दृश्यते खलु? एतावता अस्माभिः पठितं, भवन्तः सर्वे अपि अवगतवन्तः इति मत्वा अहम् अग्रे सरामि। अग्रिमं सूत्रमस्ति तुल्यास्य प्रयत्नं सवर्णम्। तुल्यस्य प्रयत्नं सवर्णम्। अस्तु, सवर्णसंज्ञा अनेन क्रियते। कस्य कस्य सवर्णसंज्ञा भवति? What are the similar vowels or varnas? For that, sutra is tulya asya prayatnam. तुल्य इत्युक्ते समानः। आस्य नाम आस्यम actually it means mukham, that which is being in the mouth, it called asyam. आस्ये भवम अथवा मुखे भवम इत्युक्ते आस्यम, that which created in mouth, that is called asya. Asya means what? Sthanam, स्थान प्रयत्न इति अवगमने भवतु। स्थान, ठीक है। प्रयत्न नाम efforts. If here prayatnam is taken little bit different way, abhyantara prayatna and bahya prayatna, that will be elaborated. Okay, now let's see the vritti or sutrartha. तालु आदि स्थानम आभ्यंतर प्रयत्नः इति एतद्वयं यस्य एन तुल्यं तन्मितः सवर्णसंज्ञं स्यात्। अवगतम्? तालु आदि स्थानम, तालवादि स्थानं, तालवादि स्थानानि ज्ञायन्ते खलु? तालु कंठ, यदि न ज्ञायते अत्र स्पष्टीक्रियते, अग्रे तु स्पष्टी भविष्यति। अस्तु, तालवादि स्थानः तथा आभ्यंतर प्रयत्नः ययोः वर्णयोः समानः भवति। तन्मितः, मितः नाम उनकी जोड़ी, उन दोनों को क्या कहा जाएगा? सवर्ण कहा जाएगा। ओके, ठीक है। अभी मैं एक लेटर आपको देता हूं। क ख इति वर्णद्वयम्। ककारस्य उच्चारण स्थानं किम्? कंठे। कंठः। त खकारस्य ख इति वर्णस्य उच्चारण स्थानं किम्? कंठ एव इति कृत्वा ककार तथा खकार इति द्वयमपि सवर्णः, तन्मितः सवर्णः अस्ति। अवगतम्? तस्य कंठस्थानं समानम् अस्ति तथा आभ्यंतर प्रयत्नः अपि समानः अस्ति इति कृत्वा उभयं वर्णः समानः, तत् सवर्ण इति संज्ञया ज्ञायते। अ आ
इत्यस्य अपि स्थान समानं तथा प्रयत्नः अपि समानः इति कृत्वा अ आ परस्परं सवर्णं संज्ञां प्राप्नुवन्ति प्राप्नुतः। अवगतम्? Just like pa, pha. प फ ब भ ते सर्वेपि समानवर्ण सवर्णाः सवर्णीयाः। प फ ब भ म तथा क ख ग ग ङ ते सर्वेपि सवर्णीयाः भवन्ति, उच्चारणस्थानं समानं वर्तते इति कृत्वा। अभ्यन्तरप्रयत्नविषये अत्रैव अग्रे वक्ष्यते। अस्तु, अधुना वार्तिककाराः वदन्ति लृवर्णयोः मितः सावर्ण्यं वाच्यं। वस्तुतः ऋवर्णः मूर्धन्यः, लृ इति वर्णः लृतुलसानां दन्ताः दन्त्यवर्णः वर्तते। वस्तुतः तेषां स्थानः अथवा स्थानं समानं नास्ति इति कृत्वा ते समानं न भवेयुः, सवर्णीयाः न भवेयुः। किन्तु वार्तिककाराः आगच्छन्ति, ते वदन्ति ऋकारस्य तथा लृकारस्य उभयोः वर्णयोः मितः सावर्ण्यं वाच्यं। दे आर सवर्ण टू ईच अदर, राइट? अस्तु, तथा स्वीकृतं। ततः अग्रिमा पंक्ति वर्तते। एकां पंक्तिम् अहं बोधयामि, अनन्तरम् अग्रिमानि अथवा अग्रिमाः पंक्तयः भवद्भिः वक्तव्याः। तस्य अर्थः एकमेव बोधयामि। अ कु ह विसर्जनीयानां कण्ठः। कण्ठः इति उच्चारणस्थानं कस्य अथवा केषां वर्णानाम् इति चेत् अ। अ इति कथनेन 18 भेदाः स्वीकरणीयाः। ह्रस्वः, दीर्घः तथा प्लुतः, उदात्त अनुदात्त स्वरितः इति कृत्वा 9 भेदाः, पुनः अनुनासिक अननुनासिक इति कृत्वा 18 भेदाः अकारस्य स्वीकरणीयाः अ इति कथनेन। कु इत्युक्ते कवर्गः। कवर्गः अवगतं? क ख ग घ ङ। तथा ह अन्ते विसर्गः। एतेषां सर्वेषाम् उच्चारण स्थानमस्ति कण्ठः। अकारस्य नाम सर्वेपि भेदाः 18 भेदाः अकारस्य स्वीकरणीयाः। कु इत्युक्ते क ख ग घ ङ। ह इति वर्णः तथा विसर्गः। एतेषां सर्वेषां स्थानं किम्? उच्चारणस्थानमस्ति कण्ठः। अवगतम्? एवमेव प्रकारेण अग्रिमं सूत्रं वक्तव्यम्। अग्रिमा पंक्ति वक्तव्या। इचुयशानां तालु इत्युक्ते किम्? इ इति कथनेन किं भवति? इ इ सर्वेपि 18 भेदाः। इ इति वर्णस्य 18 भेदाः। चु इति कथनेन वर्णमाला च च चि चि चु चु। च वर्गः इति वक्तव्यः। च छ ज झ य इति वक्तव्यम्। अस्तु, ततः य तथा श इत्यादीनाम् अन्यत्र तु षष्ठी विभक्ति उपयुक्ता, तावदेव षष्ठी बहुवचनम्। इचुयशानां किम् उच्चारणस्थानम् इति चेत् तालु, पैलेट। अस्तु, ततः अग्रिमं सूत्रम्। ऋटुरषाणां मूर्धा। ऋ 18 भेदाः। टु इत्युक्ते ट वर्गः। टु नाम ट ठ ड ढ न तथा र तथा मूर्धन्यषकारः। एतेषां स्थानं मूर्धास्थानम्। अस्तु, लृतुलसानां दन्ताः इत्युक्ते 18 न, लृ इत्यस्य केवल 12 भवेत्। कस्मात्? तस्य दीर्घ अभावात्। तु नाम तथ दध न
हाँ त आणि प्लस स. स दन्तः मृदुलसानां दन्तः, तेषां स्थानं दन्त इति स्थानम्. अस्तु, अग्रिमं किञ्चित्. उपूपध्मानीयानाम् ओष्ठौ. उ इति कथनेन उ इत्यस्य अष्टादश भेदाः. उपध्मानीयानाम्, उपध्मानीय इत्युक्ते यदा विसर्गस्य पुरतः प फ इति वर्णद्वयम् आयाति तदा सः विसर्गः एव उपध्मानीय इति नाम्ना ज्ञायते. इदं सूत्रं पुनः एकवारम् अवगच्छन्तु. उ इत्युक्ते उ इति स्वरस्य अष्टादश भेदाः. पु इत्यत्र पु दीर्घः दृश्यते खलु. तत्र वस्तुतः ह्रस्वः पु स्वीकरणीयः. पु इत्युक्ते प फ ब भ म. अस्तु, अधुना ह्रस्व पु इति निष्कासनीयः. उपध्मानीयः उ प्लस उ दीर्घ अभूत्. वस्तुतः तत्र पु इति ह्रस्वः प्लस उपध्मानीयः शब्दः वर्तते. दीर्घादेशो भूत्वा उपूपध्मानीय इति स्थापितः तैः. उ इत्यस्य अष्टादश भेदाः. पु इत्युक्ते प फ ब भ म. ततः उपध्मानीय नाम यदा विसर्गः प फ इत्यादि समवेतं भवति तदा ते वर्णाः औष्ठम् औष्ठौ इति उक्तं. यतोहि औष्ठद्वयं वर्तते, तेषां स्थानमस्ति औष्ठस्थानम्. औष्ठौ इति अवगतं. पुनः एकं. यमङ्गणनानां नासिका च ञ म ग. सर्वमङ्गलनानां नासिका च. वर्गमध्ये प्रत्येकं वर्गे पञ्चमम् अक्षरं वर्तते. य म ग न न. तेषां नासिका इति स्थानं वर्तते. अस्तु, अग्रिमम्. एदैतोः कण्ठतालु. एदैतोः कण्ठतालु. एदैतोः कण्ठतालु. अस्तु, अत्र ऐ तथा ए तथा ऐ इति वर्णद्वयमस्ति. यदा यदा तत्र तकारः इति स्थाप्यते एत् ऐत् इत्युक्ते किं, यत्र यत्र तः तकारः उपयुज्यते तेन तकारेण यदि सः तकारः ह्रस्ववर्णात् उपयुक्तः, उदाहरणार्थम् अत् इति, यदा यदा तत्र तकारः भवति आफ्टर any swara, that time what we have to understand, we have to take that particular rasva varna athva dirgha varna. If there is a takara before a, it means we have to take rasva wala a. If it is at means what, we have to take dirgha wala a. Particularly there we should not take all ashtadasha vedaha. So now here I plus the they have said. So et ityukte ekarah, ait ityukte aikarah. तेषां स्थानं किं, तेषां स्थानं कण्ठतालु. तयोः स्थानम् इति वक्तव्यं. बहुवचनस्य सर्वदा उपयोगः मया क्रियते. द्वयोः स्थानमस्ति कण्ठतालु. कण्ठः अपि तालु अपि. तस्य अग्रिमेषु सूत्रेषु तत्र उपयोगः भविष्यति. अस्तु, तथैव ओदौतोः कण्ठोष्ठम्. ओकारस्य तथा औकारस्य स्थानमस्ति कण्ठोष्ठम्. कण्ठ प्लस ओष्ठम्. ओष्ठम् इति वक्तव्यं. यदि तद्वर्णः ओ इति किं चेत् कण्ठौष्ठ्यम् इति वक्तव्यम्. अस्तु, क इति कः इति चेत् कण्ठ्यवर्णः. स्थानमस्ति कण्ठ, क इति कण्ठ्यवर्णः इति वक्तव्यं. तथा इ च इति दन्त्यवर्णः.
तेषां स्थानं यदि पृच्छ्यते चेत् दन्तस्थानं, यदि सः कः इति चेत् दन्त्य, तथा वक्तव्यं। मूर्धा इत्युक्ते मूर्धन्य, ऋ इति मूर्धन्यः, लृ इति दन्त्य इति वक्तव्यम्, उ इति ओष्ठ्य इति वक्तव्यम्। अस्तु, वकारस्य विशिष्टं स्थानं, वकारस्य दन्त अपि ओष्ठम् अपि, दन्तोष्ठम्। एतावता अवगतम्? अस्तु, जिह्वामूलीयस्य जिह्वामूलम्। अधुना वदन्तु। यदा जिह्वामूलम्, जीवामूलम्। हाँ, जिह्वामूलीयः नाम किं? यदा विसर्गस्य पुरतः क ख आयाति तदा सः विसर्गः एव नूतनं संज्ञां लभते, सा संज्ञा अस्ति जिह्वामूल। जिह्वायाः मूलम् इति जिह्वामूलम्। अक् अक् इति उच्चारणवेलायां जिह्वामूलस्य साहाय्यं स्वीक्रियते अस्माभिः इति कृत्वा ते जिह्वामूलं, तेषां स्थानं। नासिका अनुस्वारस्य, अनुस्वारस्य स्थानं किम् इति चेत् अनुस्वारस्य स्थानमस्ति नासिका। एतावता किम् अभवत्? एतावता अस्माभिः स्थानं दृष्टं। सूत्रं किम् आसीत्? तुल्यास्य प्रयत्नम्। आस्यं नाम अस्माभिः स्थानम् इति अर्थः कृतः। आस्यम् इत्युक्ते स्थानं। चित् स्थानविषये सर्वेपि प्रकाराः अस्माभिः दृष्टाः। कण्ठस्थानं किं, तालुस्थानं किं, मूर्धा, मूर्धन्यवर्णाः, दन्त्यवर्णाः, कण्ठोष्ठवर्णाः, कण्ठतालुवर्णाः, सर्वेपि अस्माभिः स्थानकृद्भेदाः दृष्टाः। अवशिष्टः कः अधुना? प्रयत्नम्। अधुना प्रयत्नः द्विधा। प्रयत्नस्य प्रकारद्वयं भवति। यत्नः द्विधा। पुनः एकवारं सूत्रं दर्शयामि। तुल्य आस्य, आस्य इत्यस्य अर्थः कृतः स्थानम्। एतावता क्लियर्? यस्य स्थानं समानं भवति सः परस्परं सवर्णः। यस्य प्रयत्नः समानः भवति सः अपि सवर्णः। इदं सूत्रम् एवम् अवगन्तव्यं। यस्य यस्य वर्णस्य, ययोः वर्णयोः स्थानं तथा च आभ्यन्तरप्रयत्नः समानः, तयोः उभयोः सवर्णः इति भवति। परस्परं ते तयोः अथवा तौ वर्णौ सवर्णौ इति। अस्तु, अधुना प्रयत्नं प्रति आगच्छामः। यत्नः द्विधा। उच्चारणवेलायां यः यत्नः क्रियते सः द्विधा भवति। तद्विषये किञ्चित्। आभ्यन्तरो बाह्यश्च। अभ्यन्तरो बाह्यश्च। समीचीनम्। अधुना प्रयत्नविषये आभ्यन्तर नाम इंटर्नल, बाह्यं नाम external. Now these are just names. Abhyantara is made before the sound is heard. साउंड आने के पहले जो अंदर जो प्रयत्न होता है ना, उसको बोलते हैं अभ्यंतर प्रयत्न. एंड वेर एज बाह्य प्रयत्न इज मेड while making sound. So now within these two prayatnas we have to we have to take only abhyantara prayatna. Abhyantara prayatna plus sthanam, if they both are same, then those both letters are called savarna. Is that clear? Okay, now let's see yatno dvidha abhyantaro bahyascha. First prayatna is abhyantara prayatna, second is bahya prayatna. Now agrima pankti vartate. Adyah panchadha. आद्यः पञ्चधा. Now there is a big line.
स्पृष्टेशत् स्पृष्टेशद्विवृत्त विवृत्त संवृत्त भेदात् स्प्लिट् कृत्वा वदामि स्पृष्टेशद्विवृत्तविवृत्तसंवृत्तभेदात् समीचीनं वेरी नाइस स्पृष्ट स्प्लिट् कृत्वा लिखन्तु स्पृष्ट ईषत् स्पृष्ट ईषत् विवृत्त विवृत संवृत भेदा स्पृष्ट प्रयत्न प्रथमः ईषत् स्पृष्ट द्वितीयः ईषद् विवृत्तः तृतीयः विवृतः पंचमः एंड संवृतः पंचमः अविवृत्तः इति चतुर्थः मया पंचमम् उक्तम् ईषत् अधुना तस्य आङ्ग्लभाषायां किञ्चित् विवरणं ददामि स्पृष्टम् इत्युक्ते काण्टाक्ट् when it touches स्पर्शम् इति अर्थः कर्तुं शक्यते स्पृष्ट ततः ईषत् स्पृष्टं मीन्स् स्लाइट टच किंचित इत्यस्य समानार्थी शब्द वर्तते ईषत् ईषत् नाम किंचित ईषत् स्पृष्टं लिटल टच और स्लाइट टच विवृत्तम विवृत्तम इत्युक्ते ओपन हियर थर्ड प्रकार इज ईषद् विवृत्तम लिटल बिट ओपन and vivrittam means open and samvrittam means contracted Shrink. संकुचित संकुचित जिसको बोला जाता है ना संकुचित ठीक है कॉन्ट्रॅक्शन बरोबर आहे हाँ तो स्पृष्ट ईषत् स्पृष्ट विवृत्त ईषद् विवृत्त दैट वे वी कैन अंडरस्टैंड एंड संवृत्त इति पंच प्रकाराः अधुना प्रत्येकस्य वर्णाः अपि बोध्यन्ते तत्र स्पृष्टप्रयत्नं स्पर्शानाम् इत्युक्ते स्पर्शाः इत्युक्ते किम् इति चेत् तत्र अग्रिमा पंक्ति अग्रे आगमिष्यति स्पर्श कहाँ गया हाँ तत्र स्पृष्टप्रयत्नं स्पर्शानाम् इत्युक्ते किम् इति चेत् अग्रे विव्रियते तस्मिन् विषये स्पर्शाः पश्यन्तु अत्र क क ख ग घ ङ च छ ज झ ञ ट ठ ड ढ ण त थ द ध न प फ ब भ म अत्र तु क्रमः विपरीततया दत्तः किन्तु ते सर्वेपि वर्गीयव्यञ्जनाः स्पर्शाः इति नाम्ना ज्ञायन्ते क ख ग घ ङ च छ ज झ ञ ट ठ ड ढ ण त थ द ध न प फ ब भ म एते 25 वर्णाः स्पर्शाः इति नाम्ना ज्ञायन्ते अस्तु प्रथमः प्रकारः समाप्तः स्पृष्टः प्रयत्नः स्पृष्ट प्रयत्नीयाः वर्णाः के इति चेत् क ख ग घ ङ च छ ज झ ञ ट ठ ड ढ ण त थ द ध न प फ ब भ म एतावता क्लियर् अस्तु अग्रिमः प्रकारः कः आसीत् ईषत् स्पृष्ट इत्युक्ते किं स्लाइट टच चेत् केषां वर्णानाम् ईषत् स्पृष्ट प्रयत्नो भवति इति चेत् य व र ल उच्यते ईषत् स्पृष्टम् अन्तस्थानां नाम य र ल व इति इत्येषां वर्णानाम् ईषत् स्पृष्टम् इति प्रयत्नः वर्तते ईषत् स्पृष्टम् इति प्रयत्नम् अस्तु क्लियर् वर्तते अस्तु तृतीयं प्रकारम् ईषद् विवृतम् ईषद् विवृत्तं केषां प्रयत्नम् इति चेत् ईषद् विवृत्तम् ऊष्मनां नाम किम् श ष स एंड ह इत्येषाम् ईषद् विवृत्तं
प्रयत्नं भवति। ईषद्विवृत्तः इति तेषां प्रयत्नः। अस्तु, ततः विवृत इति उक्तं। विवृत विवृत नाम किम्? ओपन्। While speaking some letters you will open your mouth, like for example तैः दत्तं विवृतं स्वराणां। स्वर उच्चारण वेलायाम् अस्माकं मुखं विवृतं भवति, अ आ इ उ उ इत्यादिकम्। अस्तु, चेत् सर्वेषां स्वराणां प्रयत्नः कः इति पृच्छ्यते चेत् सर्वेषां स्वराणां प्रयत्नः अस्ति विवृतप्रयत्नः। अस्तु, अधुना किञ्चित् विशिष्टं पुनः। ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं। When we use अवर्ण, तदा अवर्णस्य उपयोगवेलायां तस्य प्रयत्नः भवति संवृत। वस्तुतः सर्वेषां स्वराणां प्रयत्नः अस्ति विवृतं, किन्तु यदा तस्य प्रयोगः क्रियते प्रयोगकरणवेलायां तस्य संवृत इति प्रयत्नः स्वीक्रियते। ठीक है। यदा यदा रूपसिद्धि क्रियते तस्मिन् विषये अधुना वक्तव्यं। प्रक्रियादशायां तु विवृत्तम् एव। यदा यदा प्रक्रिया जायमाना वर्तते, यदा सवर्णसन्धि क्रियते, प्रक्रियादशायां सः वर्णः treated as vivrutt, and when sandhi is done, that time I can go back to samvrutta prayatna. Okay, is that clear? Now actually savarna saujna we have seen. For savarna saujna we need sthanam as well as prayatna. Prayatna, among prayatna also we need only abhyantara prayatna. We don't need bahya prayatna right now. But prakaranam is going on like abhyantara and bahya. So Panini ji or Varadrajacharya ji is putting bahya prayatna also to understand what is bahya prayatna. Abhyantara prayatna is only needed, not bahya. But he has introduced bahya prayatna, abhyantara prayatna. So he is thinking, let me introduce bahya prayatna also. So now he is talking about bahya prayatna. Bahya prayatnastvekadashadha. बाह्य प्रयत्न Bahya prayatnastu. बाह्य प्रयत्नस्त्वेकादशधा। एकादशदाः बाह्य प्रयत्नानाम् एकादश भेदाः भवन्ति। के च ते इति चेत् विवारः, संवारः, श्वासः, नादः, घोषः, अघोषः, अल्पप्राणः, महाप्राणः, उदात्तः, अनुदात्तः, स्वरितः च इति। विवारः फर्स्ट, संवारः द्वितीयः, श्वासः, नादः, घोषः, अघोषः, अल्पप्राण, महाप्राण, उदात्त, अनुदात्त, स्वरित इति एकादश भेदाः। अस्तु, तत्रापि खर्, अधुना अहं पृच्छामि, प्रश्नाः सन्ति। खर् इति प्रत्याहारे के वर्णाः आयान्ति? खर् इति विशिष्टः प्रत्याहारः, यथा अच्। यथा अच् वदामः तदा तत्र अयून् ऋल् ऋक् ए ओङ् ऐ औच् इत्यत्र विद्यमानाः सर्वेऽपि स्वराः स्वीक्रियन्ते। तथैव यदा खर् इति वदामः, खर् प्रत्याहारे के आगच्छन्ति? ख फ छ ठ ख चट त व क। अन्तिमः वर्णः न स्वीकरणीयः। कप, शश नाम किं? सर्वेपि कठोर वर्णाः। खर् इति प्रत्याहारे सर्वेपि कठोर वर्णाः सन्ति। तेषां बाह्यप्रयत्नः कः इति चेत् खरः
विवाराः श्वासाः अघोषाः इति बाह्यप्रयत्नः। कठोरव्यञ्जनानां विवार श्वास अघोष इति बाह्यप्रयत्नः भवति इति अर्थः। अस्तु, हर्ष इति प्रत्याहारः। हर्ष प्रत्याहारः, हर्ष प्रत्याहारे के आयान्ति? ह य व र ल यम गण नम झब घड़धश नाम जब गड़दश जब गड़द हाँ अप टू जबगडदश। नाम किं? सर्वेपि हश मृदु हश प्रत्याहार वर्णाः। हर्ष यदा यदा उच्यते हर्ष प्रत्याहारं नाम किं? सर्वेपि मृदुवर्णाः मृदु हर्ष इति प्रत्याहारेण ज्ञायन्ते। पश्यन्तु कियत् ह्रस्वं कृतं। खर इति कथनेन सर्वेपि हार्ड कॉन्सोनेंट्स स्वीक्रियन्ते। हर्ष इति कथनेन सर्वेपि मृदु वर्णाः स्वीक्रियन्ते। अस्तु, तेषां स्थानं किं? तेषां प्रयत्नः कः? बाह्यप्रयत्नः इति चेत् हर्षः संवाराः नादाः घोषाः इति तेषां बाह्यप्रयत्नः। अस्तु, अधुना पुनः वर्गाणां प्रथमः तृतीयः पञ्चमाः। प्रथम तृतीय पञ्चमाः यनश्च अल्पप्राणाः। अधुना प्राणविषये किञ्चित् उच्यते। अल्पप्राणीयवर्णाः के? महाप्राणीयः वर्णाः के इति चेत् प्रथमतया अल्पप्राणाः वीर्यन्ते। केषां केषाम् अल्पप्राणः भवति? अधुना कख गगङ्ग तच जजय टठ ददन तथ ददन पफ पप म इति पञ्च वर्गाः। तत्र प्रथमः तृतीयः तथा पञ्चमः वर्णाः। प्रथम नाम किं? क च ट त प इति प्रथमः। ततः ग ज ड द ब इति तृतीयः। यमङ्गणनम् इति पञ्चमः। तेषां किं? पुनः तैः ऐड् कृतं यण्। यन् इत्युक्ते य व र तथा ल इत्येषां सर्वेषाम् अल्पप्राणः। ते सर्वेपि अल्पप्राणीयवर्णाः। कजडतप गजडदब यमङ्गणनं प्लस य व र ल इत्येषाम् अल्पप्राणः भवति। तेषाम् उच्चारणवेलायाम् अधिकः प्राणः न उपयुज्यते इति अर्थः। अस्तु, तथा वर्णानां द्वितीयचतुर्थौ शलश्च महाप्राणाः। अधुना अवशिष्टा के इति चेत् वर्गाणां द्वितीया तथा चतुर्थी अथवा चतुर्थः वर्णाः। ख फ छ ठ थ घ झ ढ ध भ तथा श ष स एते के? इत्येषां महाप्राणः। इत्येषां वर्णानाम् उच्चारणकाले महाप्राणः उपयुज्यते। अधिकः प्राणः इति अर्थः। अस्तु, स्पर्शः स्पर्शः इति उक्तमासीत्। तत्र स्पृष्टप्रयत्नः स्पर्शानां नाम स्पर्शः स्थानीयः वर्णाः के इति प्रश्नः आसीत्। इति कृत्वा ते वदन्ति कादयो मावसानः स्पर्शाः। क आदि येषां तथा म येषाम् अन्ते वर्तते। अवसान नाम अन्त, आदि नाम स्टार्टिंग। दैट विच बिगिन्स विथ क एंड्स विथ म नाम किं? क ख ग ग च छ ज ज य ट ठ ड द न त थ द न प फ ब ब म। These all letters are called sparsha iti. Their prayatna is sparsha prayatna. अस्तु, अत्रैव अन्तस्थ इति शब्दः उपयुक्तः आसीत्। अन्तस्थः अन्तस्थ इत्युक्ते किम्? उच्यते यणोन्तस्थाः। यण् इति प्रत्याहारे के आयान्ति? यण् प्रत्याहारे दैट दिस वाला यकार यवर ल
यमगणन न न न न न। यण् इत्युक्ते हयवरट् लन्, तत्र यवरट् लन् इति एतावता आगच्छति चेत् य व र एण्ड् ल इति चत्वारः स्वीकरणीयाः। यवरल यण् इति कथनेन अन्तस्थाः स्वीकरणीयाः, तेषाम् अन्तस्थाः इति संज्ञा भवति, अन्तस्थिताः इति। ततः ईषद् विवृत्तं स्लैट्लि ओपन् ऊष्मणाम् इति संज्ञा उक्ता। ऊष्म ऊष्माणः कः इति चेत् शल् ऊष्माणः। शल् इत्युक्ते किम्? शल् इति प्रत्याहारे के आयन्ति? षषसर षषसर प्लस सह करेक्ट। नाउ इफ यू सी सूत्रस्, ह इति वर्णः द्विवारम् उपयुक्तं। हयवरट्, पुनः अन्ते अपि शशसर् हल् इति माहेश्वरसूत्रेषु द्विवारं हकारः उपयुज्यते। तस्य प्रयोजनं किम् इति चेत् अत्र प्रयोजनं वर्तते। एकं प्रयोजनं तस्य हकारस्य मृदुव्यञ्जने अपि समावेशः, तस्य ऊष्माणः नाम ऊष्मप्रयत्नदर्शनार्थं तत्र हकारः आवश्यकः आसीत् इति कृत्वा पुनः शल ऊष्माणः इति कृत्वा तस्य अपि तत्र हकारस्य स्वीकारः क्रियते इति कृत्वा तैः द्विवारं हकारः स्थापितः। प्रयोजनम् अनुद्दिश्य पाणिनिमहर्षिः न किमपि करोति। अस्तु, ततः किम् उक्तमासीत्? विवृत्तः स्वराणां। किन्तु स्वराः के इति चेत् अचः स्वराः। अवगतम्? अचः स्वराः। एतावता स्वराः सर्वेपि स्वराः स्वीक्रियन्ते। अधुना जिह्वामूलीयः इति कश्चन प्रकारः अत्र दृष्टः। जिह्वामूलीयः, जिह्वामूलम् इति दृष्टं चेत् तत् किम् इति चेत् अयं विसर्गः वर्तते। यदि विसर्गः अर्धविसर्गः ततः क अथवा खकार आगच्छति चेत् तस्य संज्ञा भवति जिह्वामूलीय। तस्मिन् विषये अख् अख् इति कखाभ्यां प्राग् अर्धविसर्गसदृशो यो भवति सः जिह्वामूलीयः इति। यदि विसर्ग अर्धविसर्गः सदृशः यः भवति सः जिह्वामूलीय। किन्तु कस्य प्राक् इति चेत् क अथवा ख, कखाभ्यां प्राक् यदि विसर्गः भवति तस्य जिह्वामूलीयः। तथैव प फ अक् अप् इति पफाभ्यां प्राक् अर्धसर्ग विसर्गसदृशः यः भवति सः उपध्मानीयः इति अवगन्तव्यः। अस्तु, ततः एतावता स्पष्टं? यदि विसर्गस्य पुरतः पफ आयाति चेत् सः उपध्मानीयः विसर्ग, यदि कख आयाति चेत् जिह्वामूलीयः विसर्गः। अधुना निमेषमेकम् अस्ति। अम् अह इति परौ अनुस्वार विसर्गौ। यदि स्वरस्य उपरि बिन्दु दीयते सः अनुस्वार इति नाम्ना ज्ञायते। विसर्गस्य स्वरस्य पुरतः यदि अनुस्वारद्वयं बिन्दुद्वयं स्थाप्यते चेत् सः विसर्गः इति पुनः विवृष्यामि अग्रिमे पाठे। चिन्तनं कुर्वन्तु, एतावता स्पष्टं स्यात्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्ति शान्ति शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। एतत्